मङ्गलः देवी सिद्ध्या सन्दः तततरवन्नाः कल्पस्वमानो करालाम् पुण्याद्या पुण्यसन्दोः भगवत स्वरूपा देवी देवी नमामि। ॐ ग्रीं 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 ह्रीं ह्रीं ह्रूं हुं दक्षिणकालिके ॐ ग्रीं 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 ह्रीं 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 ह्रूं हुं स्वाहा। सिद्ध्याय भगवतः श्रीचण्डिकाय चरणारविन्द प्राप्त्यर्थे भगवदेवाभ्यः रक्तपुष्पार्पणेन प्रियताः देवाय सिद्धचण्डीः प्रपन्न परजुद्धा मौलचण्डीः अमृता हे चण्डी सिद्धरूपः सहतसरयुद्ध देवस्वमानो नमामि। हे चण्डी सिद्धरूपः सहतसरयुद्ध वेदस्य।